काञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियम् बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविर्दस्थितां माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलैः रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतिर्दधानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला कटाक्षविभवै आनन्दयन्ती हरिं सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीं पद्मं कौस्तुभरत्नमप्यविरतं संबिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम् काञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियम् बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविर्दस्थितां माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलैः रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतिर्दधानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला
कटाक्षविभवै आनन्दयन्ती हरिम् सिन्दूरारुणकान्तिमव्यवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीम् पद्मं कौस्तुभरत्नमप्यविरतं सम्बिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम् काञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियम् बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविन्दस्थिताम् माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलैः रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतीर्धदानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला कटाक्षविभवै आनन्दयन्ती हरिम् सिन्दूरारुणकान्तिमव्यवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीम् पद्मं कौस्तुभरत्नमप्यविरतं सम्बिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम् काञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः
रासिच्यमानां श्रियम् बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविन्दस्थितां माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलै रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतिर्दधानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला कटाक्षविभवै आनन्दयन्ती हरिम् सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीम् पद्मं कौस्तुभरत्नमप्यविरतं संबिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम् काञ्चाकाञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियम् बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविन्दस्थितां माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलै रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतिर्दधानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला कटाक्षविभवै आनन्दयन्ती हरिम् सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं
कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीम् पद्मं कौस्तुभरत्नमप्यविरतं संबिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम्। काञ्चनसन्निभां हिमगिरिप्रख्यै चतुर्भिर्गजैः हस्तोक्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियं बिभ्राणां वरमब्जयुग्ममभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बललितां वन्दे रविन्दस्थिताम् माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैश्चतुर्भिर्गजैः हस्ताग्राहितरत्नकुम्भसलिलैः रासिच्यमानां मुदा हस्ताब्जैर्वरदानमम्बुजयुगा भीतिर्दधानां हरेः कान्तां काङ्क्षितपारिजातलतिकां वन्दे सरोजासना आसीना सरसीरुहे स्मितमुखी हस्ताम्बुजैर्बिभ्रती दानं पद्मयुगाभये च वपुषा सौदामिनी सन्निभा मुक्ताहारविराजमानपृथुलोत्तुङ्गस्तनोद्भासिनी पायाद्वः कमला कटाक्षविभवै आनन्दयन्ती हरिम् सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदाहरकुण्डलकटी सूत्रादिभिर्भूषिता हस्ताब्जैर्वसुपत्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशं सेवे प्रियां शार्ङ्गिणः बालार्कद्युतिमिन्दुखण्डविलसत्कोटीरहारोज्ज्वलां रत्नकल्पविभूषितां कुचनतां शालेः करैर्मञ्जरीम् पद्मं कौस्तुभरत्नमप्यविरतं संबिभ्रतीं सस्मितां पुल्लाम्भोजविलोचनत्रययुतां वन्दे परां देवताम्। इति श्रीकमला कमलात्मिकाध्यानं सम्पूर्णम्।